संस्कृत भाषा शिक्षण में आपका स्वागत है। इस पाठ के आरंभ में हम वाक्य विस्तारण का अभ्यास देखेंगे और बाद में यत् तत् शब्दों के बारे में जानकारी प्राप्त करेंगे। नमो नमः। नमो नमः। सर्वेषां हार्दं स्वागतम्। अद्य सम्भाषणस्य अभ्यासं कुर्मः वा? अस्तु, कुर्मः। इदानीं सुदीर्घं वाक्यं रचयामः। आरम्भम् अहं करोमि, अनन्तरं भवन्तः वदन्तु। प्रेषितवान्। अन्यं शब्दं योजयित्वा वाक्यं वदन्तु। कः वदति? वदतु। गोपालः प्रेषितवान्। उत्तमम्। भवती वदतु। राधेशः प्रेषितवान्। उत्तमम्। बालकः प्रेषितवान्। भवान् वदतु। रामः प्रेषितवान्। समीचीनं। वदतु। गणेशः प्रेषितवान्। उत्तमम्। मुकुन्दः प्रेषितवान्। मुकुन्दः प्रेषितवान्। उत्तमम्। उपविशतु। मुकुन्दः प्रेषितवान्। मुकुन्दः किं प्रेषितवान्? कः वदति? मुकुन्दः पुष्पाणि प्रेषितवान्। मुकुन्दः पुस्तकानि प्रेषितवान्। समीचीनम्। मुकुन्दः फलानि प्रेषितवान्। उत्तमम्। मुकुन्दः पत्राणि प्रेषितवान्। मुकुन्दः पत्राणि प्रेषितवान्। मुकुन्दः पत्राणि कुत्र प्रेषितवान्? कः वदति? मुकुन्दः पत्राणि पाठशालां प्रेषितवान्। समीचीनम्। मुकुन्दः पत्राणि गृहं प्रेषितवान्। पुनः एकवारं वदतु। मुकुन्दः पत्राणि गृहं प्रेषितवान्। मुकुन्दः पत्राणि गृहं प्रेषितवान्। समीचीनम्। भवान् वदतु। मुकुन्दः पत्राणि पत्रालयं प्रेषितवान्। मुकुन्दः पत्राणि विदेशं प्रेषितवान्। मुकुन्दः पत्राणि विदेशं प्रेषितवान्। मुकुन्दः पत्राणि विदेशं प्रेषितवान्। मुकुन्दः पत्राणि विदेशं कदा प्रेषितवान्? कः वदति? मुकुन्दः पत्राणि विदेशं सायंकाले प्रेषितवान्। समीचीनम्। मुकुन्दः पत्राणि विदेशं प्रातः प्रेषितवान्। समीचीनम्। वदतु। मुकुन्दः पत्राणि विदेशं श्वः प्रेषितवान्। श्वः न, ह्यः प्रेषितवान्। पुनः वदतु। मुकुन्दः पत्राणि विदेशं ह्यः प्रेषितवान्। समीचीनम्। उपविशतु। मुकुन्दः पत्राणि विदेशं ह्यः प्रेषितवान्। मुकुन्दः पत्राणि विदेशं ह्यः कथं प्रेषितवान्? वदतु। मुकुन्दः पत्राणि विदेशं ह्यः हस्तेन प्रेषितवान्। समीचीनम्। मुकुन्दः पत्राणि विदेशं ह्यः शीघ्रं प्रेषितवान्। समीचीनम्। मुकुन्दः पत्राणि विदेशं ह्यः विमानेन प्रेषितवान्। विमानेन प्रेषितवान्। समीचीनम्। उपविशतु। मुकुन्दः पत्राणि विदेशं ह्यः विमानेन प्रेषितवान्। उत्तिष्ठतु। भवतः नाम किम्? मम नाम मञ्जुनाथः। उपविशतु। भवतः नाम किम्? मम नाम विपिनः। यः आरम्भे उपविष्टवान् सः मञ्जुनाथः। यः आरम्भे उपविष्टवान् सः मञ्जुनाथः। यः अन्ते उपविष्टवान् सः विपिनः। यः अन्ते उपविष्टवान् सः विपिनः। कुम्भकारः। कुम्भकारः यः कुम्भं करोति सः
कुम्भकारः वदन्तु यः कुम्भं करोति सः कुम्भकारः समीचीनम् कृषिकः यः कृषिं करोति सः कृषिकः वदन्तु यः कृषिं करोति सः कृषिकः समीचीनम् शिल्पकारः यः शिल्पं करोति सः शिल्पकारः वदन्तु यः शिल्पं करोति सः शिल्पकारः समीचीनम् वणिक् यः वाणिज्यं करोति सः वणिक् वदन्तु यः वाणिज्यं करोति सः वणिक् उत्तमम् यः सः एतस्य अभ्यासं पुनः कुर्मः यथा चित्रं करोति चित्रकारः इति अहं वदामि भवन्तः यः चित्रं करोति सः चित्रकारः इति वदन्तु वदन्तु चित्रं करोति चित्रकारः यः चित्रं करोति सः चित्रकारः विनोदं करोति विदूषकः यः विनोदं करोति सः विदूषकः काव्यं लिखति कविः यः काव्यं लिखति सः कविः गायति गायकः यः गायति सः गायकः लिखति लेखकः यः लिखति सः लेखकः विद्यार्जनं करोति विद्यार्थी यः विद्यार्जनं करोति सः विद्यार्थी पाकं करोति पाचकः यः पाकं करोति सः पाचकः भिक्षां याचते भिक्षुकः यः भिक्षां याचते सः भिक्षुकः वितरति वितारकः यः वितरति सः वितारकः अभिनयं करोति अभिनेता यः अभिनयं करोति सः अभिनेता सेवां करोति सेवकः यः सेवां करोति सः सेवकः चिकित्सां करोति चिकित्सकः यः चिकित्सां करोति सः चिकित्सकः कर्म करोति कर्मकरः यः कर्म करोति सः कर्मकरः यः सः इदानीं यः सः योजयित्वा वाक्यानि वदन्तु वदतु यः वस्त्रं प्रक्षालयति सः रजकः समीचीनम् यः चित्रं लिखति सः चित्रकारः यः लोहं करोति सः लोहकारः यः लोहं करोति सः लोहकारः समीचीनम् यः भिक्षां याचते सः भिक्षुकः यः नृत्यं करोति सः नर्तकः यः मीनं गृह्णाति सः धीवरः यः वादयति सः वादकः यः युद्धं करोति सः योद्धा यः अर्चनं करोति सः अर्चकः पुनः वदतु यः अर्चनं करोति सः अर्चकः समीचीनम् यः वाहनं चालयति सः चालकः यः संशोधनं करोति सः विज्ञानी यः क्रीडति सः क्रीडालुः
वदतु। यः स्वर्णं करोति सः स्वर्णकारः। यः सीवनं करोति सः सौचिकः। यः चौर्यं करोति सः चोरः। यः रक्षति सः रक्षकः। यः लेपनं करोति सः लेपकारः। यः तक्षति सः तक्षकः। उत्तिष्ठतु। भवत्याः नाम किम्? मम नाम अश्विनी। उत्तिष्ठतु। मम नाम गौतमी। उपविशतु। आरंभे या उपविष्टवती अस्ति सा अश्विनी। आरंभे या उपविष्टवती अस्ति सा अश्विनी। अन्ते या उपविष्टवती अस्ति सा गौतमी। अन्ते या उपविष्टा अस्ति सा गौतमी। मालाकारी। या मालां करोति सा मालाकारी। या मालां करोति सा मालाकारी। सर्वे वदन्तु। या मालां करोति सा मालाकारी। समीचीनम्। भिक्षां याचते भिक्षुकी। या भिक्षां याचते सा भिक्षुकी। या भिक्षां याचते सा भिक्षुकी। समीचीनम्। तथा एव यः गायति गायकः तथा या गायति सा गायिका। वदन्तु सर्वे। या गायति सा गायिका। या शिक्षयति सा शिक्षिका। या शिक्षयति सा शिक्षिका। या वाहनं चालयति सा चालिका। या वाहनं चालयति सा चालिका। या वाद्यं वादयति सा वादिका। या वाद्यं वादयति सा वादिका। या अभिनयं करोति। वदन्तु। या अभिनयं करोति सा अभिनेत्री। लिखति। या लिखति सा लेखिका। शिक्षयति। या शिक्षयति सा शिक्षिका। या सा। सर्वे वदन्तु। या सा। पुस्तकस्य पार्श्वे यदस्ति तत् फलम्। यदस्ति तत् फलम्। पेटिकायाः उपरि यदस्ति तत् करवस्त्रम्। अहं यत् वदामि तत् शृण्वन्तु। अहं यत् वदामि तत् शृण्वन्तु। अहं यत् वदामि तत् शृण्वन्तु। अहं यत् वदामि तत् सत्यमेव। अहं यत् वदामि तत् सत्यमेव। यत् तत्। इदानीं भवन्तः यत् तत् उपयुज्य वाक्यानि वदन्तु। अहं यत् पठामि तत् न लिखामि। अहं यत् पठामि तत् न स्मरामि। अहं यत् पठामि तत् न स्मरामि। उत्तमम्। अहं यत् वदामि तत् करोमि। नगरमध्ये यत् अस्ति तत् मम गृहम्। मम हस्ते यत् अस्ति तत् उपनेत्रम्। उत्तमम्। अहं यत् पठामि तत् संस्कृतमेव। यत् विशालं नगरम् अस्ति तत् कलकत्ता नगरम्। आकाशे यत् गच्छति तत् विमानम्। आकाशे यत् गच्छति तत् विमानम्। तत्र यत् अस्ति
कृष्णफलकम्। पुनः वदतु। अत्र यत् अस्ति तत् कृष्णफलकम्। वृक्षे यत् अस्ति तत् फलम्। पेटिकायाः अन्तः यत् अस्ति तत् मम वस्त्रम्। उत्तमम्। मार्गस्य अन्ते यत् अस्ति तत् मन्दिरम्। उत्तमम्। यः, सः, या, सा, यत्, तत्। इदानीम् अहम् एकां प्रहेलिकां वदामि। एकः अस्ति, तस्य अपदो, तस्य पादः नास्ति। दूरगामी, सः दूरं गच्छति। साक्षरो, सः अक्षरं जानाति। न च पंडितः, किन्तु सः पंडितः न। अमुखः, तस्य मुखं नास्ति। स्फुटवक्ता, सम्यक् वदति। यो जानाति सः पंडितः। यः एतं जानाति सः पंडितः। कः जानाति अत्र वदन्तु? समपत्रं, पोस्ट कार्ड। यह, सह, जो, वह, इस अर्थ में इनका प्रयोग होता है। पुल्लिंग, स्त्रीलिंग और नपुंसकलिंग में इनका रूप अलग अलग होता है। जैसे यह, सह, या, सा, यत, तत्, ये दोनों नित्य संबंधी शब्द है। अब आप एक दृश्य देखिए जिसमें यह, सह, या, सा इन शब्दों का प्रयोग किया गया है। तत्र नागेन्द्रपाण्डेयः कः? यः पूजां कुर्वन्नस्ति सः नागेन्द्रपाण्डेयः। जोकनपाण्डेयः? यः सोपानानाम् उपरि स्थितवान् अस्ति सः जोखनपाण्डेयः। निर्मला का? या पीतवर्णां शाटिकां धृतवती सा एव निर्मला। गच्छन् पिपीलको याति योजनानां शतान्यपि आगच्छन् वैनतेयोऽपि पदमेकं न गच्छति गच्छन् पिपीलको याति योजनानां शतान्यपि गच्छन् पिपीलको याति योजनानां शतान्यपि आगच्छन् वैनतेयोऽपि आगच्छन् वैनतेयोऽपि पदमेकं न गच्छति पदमेकं न गच्छति। तस्य अर्थः एवम् अस्ति। पिपीलकः नाम लघुः जन्तुः। सः यदा प्रयत्नशीलः भवति सः 100 योजनानि अपि गन्तुं शक्नोति। वैनतेयः सः बलवान् गरुडः। सः प्रयत्नं यदा न करोति सः बलवान् अपि एकं पदमपि अग्रे गन्तुं न शक्नोति। अतः अस्माभिः सर्वदा प्रयत्नः करणीयः एव।
सुभाषित का अर्थ ये है, यदि एक छोटी सी चींटी भी हमेशा गतिशील रहे, अपने लक्ष्य प्राप्त करने के लिए आगे बढ़ती रहे, तो वह भी सैकड़ों मील की यात्रा तय कर सकती है। किंतु यदि एक गरुड़ पक्षी आलसी हो जाए और उसमें गतिशीलता खत्म हो जाए, तो वह एक पग भी आगे नहीं बढ़ सकता। अहम इदानीम् एकां कथां वदामि। कश्चन ग्रामः, तत्र एकस्मिन् परिवारे 7 सोदराः आसन्। ते सर्वे अलसाः, किमपि कार्यं न कुर्वन्ति स्म। कदाचित् तेषाम् इच्छा अभवत् पायसं खादनीयम् इति। ते कथञ्चित् पायसमपि कृतवन्तः, किन्तु शर्करा एव गृहे नास्ति इति तैः अनन्तरं ज्ञातम्। इदानीं कः आपणं गत्वा शर्कराम् आनयति इति तेषु मध्ये विवादः सञ्जातः। तदानीं तेषु अन्यतमः उपायमेकं सूचितवान्। वयं स्थालिकासु पायसं पूरयामः, तासां स्थालिकानां पुरतः उपविशामः। यः प्रथमम् एकं शब्दम् उच्चारयति सः विपणिं गच्छति इति। ते सर्वेपि एतद् उपायम् अङ्गीकृत्य तथा एव स्थालिकानां पुरतः उपविष्टवन्तः। ते महा अलसाः खलु, अतः एव एकशब्दमपि ते न उच्चारितवन्तः। अत्रान्तरे तत्र केचन शुनकाः आगताः। निश्चलम् उपविष्टान् तान् अलसान् दृष्ट्वा एते मृताः इति मत्वा सर्वं पायसं खादितवन्तः, परस्परम् अभिनन्दितवन्तः च। तत्पश्चात् एकः शुनकः अलसेषु अन्यतमस्य मुखस्य लेहनं कृतवान्। तदा सः क्रोधेन, रे दुष्ट, एतावत्पर्यन्तं सर्वं पायसं खादितवान्, तथापि तृप्तिः न वा? किं मामपि खादितुम् आगतवान् वा इति क्रोधेन सः अनुक्रोशन् उत्थितवान्। तदा अन्ये सर्वेपि उत्थाय एककण्ठेन एषः सम्भाषणं कृतवान्, एषः सम्भाषणं कृतवान् इति कथितवन्तः। तदानीमेव पार्श्वस्थप्रकोष्ठे सुप्तः तेषां पिता जागरितः। सः कोलाहलं श्रुत्वा बहिः आगतवान्। तदानीं सः ज्ञातवान्। ततः ज्येष्ठस्य पुत्रस्य कपोले चपेटिकां दत्त्वा, रे मूर्ख, भवान् ज्येष्ठः खलु, भवता शर्करा आनेतव्या आसीत्। भवताम् आलस्य कारणात् एव अद्य शुनकाः सर्वं पायसं खादित्वा गतवन्तः इति। आलस्यं हि मनुष्याणां परमशत्रुः इति। ततः ज्येष्ठः क्षमां याचितवान्, अन्ये अपि तम् अनुसृतवन्तः इति उक्तवान्। ज्येष्ठः पुत्रः तु क्षमां प्रार्थितवान्, अन्येपि तम् अनुसृतवन्तः। तदारभ्य सर्वे सोदराः परिश्रमेण कार्यं कुर्वन्ति स्म। सर्वे कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। इसी के साथ ही यह पाठ अब समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक धन्यवाद।